श्री शनि स्तोत्रम्। ओम शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डयो यमः सौरिः पङ्गुशग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टम गतोऽप्येष भवेदेकादशस्थवत्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेतु शनैस्तवम् तस्य सर्वे ग्रहा साधु भवन्ति सुखदायका इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम् नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशेश्चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरम्। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रियतां मम। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनाम दीर्घाङ्गो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः। शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमः। केतूनां चारुनामानि कथितानि मया तव। केतुप्रीतिकरण्याहुः पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता। पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाग्रहास्तस्य सूर्यचन्द्रादयो द्विज। धनं धान्यं धरां धर्मं
कीर्तिर्मायुर्यशः श्रियम् पुत्रान् पौत्रान् शुभां भार्यां गोविन्दे नतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं दधते ध्रुवम् दुःस्वप्ननाशना सर्वे ज्ञातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदायेति नवग्रहमहास्तवाः। श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्कासं कासप्येयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं शिरोर्धारणवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारेन्द्रपाणां च भवेद्युः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीशनिस्तोत्रम् ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुशग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टम गतोपेश भवेदेकादश स्थवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेतु शनैस्तवं तस्य सर्वे ग्रहा साधु भवन्ति सुखदायका इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्।
श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशेश्चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरम्। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थ शराहुः प्रियतां मम। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनाम दीर्घाङ्गो बहुरूपवान्। स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः। शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा। केतूनां चारुनामानि कथितानि मया तव। केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता। पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः। प्रदक्षिणाग्रहास्तस्य सूर्यचन्द्रादयो द्विज। धनं धान्यं धरां धर्मं कीर्तिर्मायुर्यशः श्रियम्। पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं दधते ध्रुवम्। दुःस्वप्ननाशना सर्वे ज्ञातिश्रेष्ठप्रसाधकाः। पितॄणां प्रीतिदायेति नवग्रहमहास्तवाः। श्रीनवग्रहस्तोत्रम्। जपाकुसुमसङ्कासं काशपेयं महाद्युतिं। तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधे शङ्खतुषाराभं शिरोर्दारणवसम्भवं। नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं। धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं। कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं। सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं। बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं। सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जनसमाभासं
रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारेन्द्रपाणां च भवेद्युः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूतेन संशय। श्रीशनिस्तोत्रम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुशग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टम गतोपेश भवेदेकादशस्थवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेतु शनैस्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायका इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम् नमस्ते सर्वभक्षाय घोररूपाय वै नमः त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशेश्चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्या द्राहुपीडा विनश्यति
रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थ शराहुः प्रियतां मम। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनाम दीर्घाङ्गो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति योत्तमा। केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकरण्याहुः पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाग्रहास्तस्य सूर्यचन्द्रादयो द्विज। धनं धान्यं धरां धर्मं कीर्तिर्मायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्दे नतिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं दधते ध्रुवं दुःस्वप्ननाशना सर्वे ज्ञातिश्रेष्ठप्रसाधकाः। पितॄणां प्रीतिदायेति नवग्रहमहास्तवाः। श्रीनवग्रहस्तोत्रम्। जपाकुसुमसङ्कासं कासप्येयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधे शङ्खतुषाराभं शिरूर्दारणवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं। धरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं। पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारीन्द्रपाणां च भवेद्युः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनं। ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीशनिस्तोत्रम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुशग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं
करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेतु शनैस्तवं तस्य सर्वे ग्रहा साधु भवन्ति सुखदायका इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशेश्चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरम्। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्यात् द्राहुपीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रियतां मम। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनाम दीर्घाङ्गो बहुरूपवान्। स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः। शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमः। केतूनां चारुनामानि कथितानि मया तव। केतुप्रीतिकरण्याहुः पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता। पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः। प्रदक्षिणाग्रहास्तस्य सूर्यचन्द्रादयो द्विज। धनं धान्यं धरां धर्मं कीर्तिर्मायुर्यशः श्रियं। पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं दधते ध्रुवम्। दुःस्वप्ननाशना सर्वे ज्ञातिश्रेष्ठप्रसाधकाः। पितॄणां प्रीतिदायेति नवग्रहमहास्तवाः। श्रीनवग्रहस्तोत्रम्। जपाकुसुमसङ्काशं
कासप्येयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं शिरूर्दारणवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारीन्द्रपाणां च भवेद्युः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूतेन संस श्रीशनिस्तोत्रम् ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्रग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टम गतोपेश भवेदेकादशस्थवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेतु शनैस्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायका इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् श्रीराहुस्तोत्रम् नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं नमस्ते सर्वभक्षाय घोररूपाय वै नमः त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी
भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशेश्चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्यात् द्राहुपीडा विनश्यति रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः स राहुः प्रियतां मम श्रीकेतुस्तोत्रम् संहिकेयो धूमनाम दीर्घाङ्गो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमः केतूनां चारुनामानि कथितानि मया तव केतुप्रीतिकरण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं कीर्तिर्मायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं दधते ध्रुवं दुःस्वप्ननाशना सर्वे ज्ञातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदायेति नवग्रहमहास्तवाः श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्कासं कासप्येयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं शिरोर्धारणवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं
यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारेन्द्रपाणां च भवेद्युः स्वप्ननाशनम् ऐश्वर्यमतुलां तेषामारोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीशनिस्तोत्रम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डयो यमः सौरिः पङ्गुश्रग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टम गतोपेश भवेदेकादशस्थवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेतु शनैस्तवम् तस्य सर्वे ग्रहा साधु भवन्ति सुखदायका इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम् नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशेश्चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यति रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः स राहुः प्रियतां मम। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनाम दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमः केतूनां चारुनामानि
कथितानि मया तव केतुप्रीतिकरण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं कीर्तिर्मायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं दधते ध्रुवं दुःस्वप्ननाशना सर्वे ज्ञातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदायेति नवग्रहमहास्तवाः श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्कासं कासप्येयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं शिरोर्धारणवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारेन्द्रपाणां च भवेद्युः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीशनिस्तोत्रम् ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्रग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः
तस्याष्टम गतोपेश भवेदेकादश स्थवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेतु शनैस्तवं तस्य सर्वे ग्रहा साधु भवन्ति सुखदायका इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रेतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भेमु यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशेश्चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्यात् द्राहुपीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थ सराहुः प्रियतां मम। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनाम दीर्घाङ्गो बहुरूपवान्। स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः। शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमः। केतूनां चारुनामानि कथितानि मया तव। केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता। पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः। प्रदक्षिणाग्रहास्तस्य सूर्यचन्द्रादयो द्विज। धनं धान्यं धरां धर्मं कीर्तिर्मायुर्यशः श्रियम्। पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं दधते ध्रुवम्। दुःस्वप्ननाशना सर्वे ज्ञातिश्रेष्ठप्रसाधकाः। पितॄणां प्रीतिदायेति नवग्रहमहास्तवाः। श्रीनवग्रहस्तोत्रम्। जपाकुसुमसङ्कासं कासप्येयं महाद्युतिं। तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधे शङ्खतुषाराभं शिरोर्दारणवसम्भवं। नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं। धरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं। कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं
रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम् देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारेन्द्रपाणां च भवेद्युः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीशनिस्तोत्रम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुशग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टम गतोपेश भवेदेकादशस्थवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेतु शनैस्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायका इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम् नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशेश्चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदं
पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्यात् द्राहुपीडा विनश्यति रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः स राहुः प्रियतां मम श्रीकेतुस्तोत्रम् संहिकेयो धूमनाम दीर्घाङ्गो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति योत्तमः केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकरण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं कीर्तिर्मायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं दधते ध्रुवं दुःस्वप्ननाशना सर्वे ज्ञातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदायेति नवग्रहमहास्तवाः श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्कासं कासप्येयं महाद्युतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं शिरोर्धारणवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारीन्द्रपाणां च भवेद्युः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः।
श्री शनि स्तोत्रम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुशग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टम गतोपेश भवेदेकादशस्थवत्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेतु शनैस्तवं तस्य सर्वे ग्रहा साधु भवन्ति सुखदायका इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशेश्चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरम्। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्यात् द्राहुपीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रियतां मम। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनाम दीर्घाङ्गो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः। शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमः। केतूनां चारुनामानि कथितानि मया तव। केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता। पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः। प्रदक्षिणाग्रहास्तस्य सूर्यचन्द्रादयो द्विज। धनं धान्यं धरां धर्मं
कीर्तिर्मायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं दधते ध्रुवम् दुःस्वप्ननाशना सर्वे ज्ञातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदायेति नवग्रहमहास्तवाः श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्कासं कासप्येयं महाद्युतिं तमूलिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं शिरूर्धारणवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारेन्द्रपाणां च भवेद्युः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तस्कराग्निसमुद्भवा ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः।